अभी हो गया, ठीक है। ओम नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ओम ॐ नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ॐ नमो भगवते ॐ नमो वासुदेवाय। भगवते वासुदेवाय। वासुदेवाय। ॐ नमो भगवते ॐ वासुदेवाय। नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ततो जयैर्मुदीरये। नष्टप्रायेषु भद्रेषु ततो अष्टप्रायेषु जयमुदीरये। भक्तेषु भागवतसेवया नष्टप्रायेषु अभद्रेषु सेवया भगवती उत्तमा नित्यं भागवत भगवति उत्तमश्लोके भक्तेर्भवति नैष्टिकी। भक्तिर्भवति भक्तिर्भवति नैष्ठिकी। नैष्ठिकी। भागवतम स्कंद 2 अध्याय 9 श्लोक संख्या 18। तद्दर्शनालात् परिप्लुतान्तरो तद्दर्शनात् तद्दर्शनाहारतरो परिप्लुतान्तरो तद्दर्शनादापरिप्लुतान्तरो तद्दर्शनालात् परिप्लुतान्तरो तद्दर्शनात् तद्दर्शनाहारत परिप्लुतान्तरो परिप्लुतान्तरो तद्दर्शनादापरिप्लुतान्तरो ऋषयत्तनुप्रेम्भराश्रुलोचनः दृश्यतनुः प्रेम भराश्रुलोचनः। विषयतनुप्रेमरासुलोचनः। प्रेमरासुलोचना ऋषयत्तनुप्रेम्भराश्रुलोचनः हृष्यं तनु दृश्यं तनुः प्रेम विषयतनुप्रेमरासुलोचनः। भराश्रुलोचनः। ननां पादाम्बुजम् अस्य विश्वश्रिक ननाम ननाम पादाम्बुजमस्य पादाम्बुजमस्य विश्वसृग। शृग श्रीमः। ननां पादाम्बुजम् अस्य विश्वश्रिक नाम ननाम नानां पादाम्बुजमस्य पदम्बुजस्य विश्वसृग। विश्वसृग् यत्परं हंस्येन पथादिज्ञते। यत्परं यत्पादमहंस्येन हंससेनं पथेऽधिगम्यते। यथा पदाधिगम्यते। यत्पारं हंस्येन पथादिज्ञते। यत्पारं यत्परं यत्पादमहंस्येन हंस्यनं पथाधिगम्यते। पथादित्य तद्दर्शनालात् परिप्लुतान्तरो तद्दर्शनम् तद्दर्शनात् आलात् तद्दर्शनात्परिलुप्तान्तरो परिप्लुतान्तरो परिप्लुत दृशयत्तनुप्रेम भराश्रुलोचनः। विसहतनु दृश्यतनुः हृष्यतनु प्रेम प्रेम भराश्रुलोचनः। प्रेमभरासुलोचनः। भराश्रुलोचनः ननां पादाम्बुजम् अस्य विश्वशृग ननाम नमाम पादाम्बुजं पादाम्बुजमस्य विश्वसृग। नानामपादाम्बुजम् अस् यत्पारं हंसेन पदादिज्ञते। यत्पारं यत्पारमहंस्येन यत्पारं पथाधिगम्यते। न यथा अधिगम्यते। अधिगम्यते। ये करिए, कौन करेंगे? हरे कृष्ण प्रभु जी, हम करते हैं।